अहं यः विधानसभायाः सदस्यः निर्वाचितः अस्मि, ईश्वरस्य शपथं स्वीकरोमि यत् अहं विधिद्वारा स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च रक्षिष्यामि। अहं भारतस्य प्रभुताम् अखण्डतां च अक्षुण्णां रक्षिष्यामि। यत् पदम् अहं गृह्णामि तच्च कर्तव्यानि श्रद्धापूर्वक निर्वहनं करिष्यामि। अहं यः विधानसभायाः सदस्यः निर्वाचितः अस्मि, ईश्वरस्य शपथं स्वीकरोमि यत् अहं विधिद्वारा स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च रक्षिष्यामि। अहं भारतस्य प्रभुताम् अखण्डतां च अक्षुण्णां रक्षिष्यामि। यत् पदम् अहं गृह्णामि तच्च कर्तव्यानि श्रद्धापूर्वक निर्वहनं करिष्यामि।